नाशयाम्यहम् अभूतिमसम्मुद्धं च सर्वान् विदुमे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करिष्यणि ईश्वरीं सर्वभूतानां ताम्योपहिमे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवादुष्टामुदारां तां पद्मनीं शरणमहं प्रपद्ये लक्ष्मै नसितां त्वां वृणे आदित्यवर्णे तमसो दिजातो वनस्पतिस्तव वक्षोदबिल्वः तस्य फलानि तपसां तस्य भालक्ष्मेः उपैतुमां देवसकः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुद्धिं ददातु मे शुक्तिपासामलामुज्येष्टामनाशयमाम्यहम् अभूतिमसम्मुद्धं च सर्वां निरुद्धमे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिवोपहिमे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवादुष्टामुदारां तां पद्मनीं शरणमहं प्रपद्ये लक्ष्मै नसितां त्वां वृणे आदित्यवर्णे तमसो दिजातो वनस्पतिस्तव वक्षोदबिल्वः तस्य फलानि तपसा नन्दस्तु रायास्य महालक्ष्मेः उपैतु मां देवसकः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुद्धिं ददातु मे शुक्तिपासामलामुज्येष्टामनाशयमाम्यहम् अभूतिमसम्मुद्धं च सर्वां निवृत्तमे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करिष्यणीं ईश्वरीं सर्वभूतानां तामिवोपहिमे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवादुष्टामुदारां तां पद्मनीं शरणमहं प्रपद्ये लक्ष्मै नसितां त्वां वृणे आदित्यवर्णे तमसो दिजातो वनस्पतिस्तव वक्षोदबिल्वः तस्य फलानि तपसा नन्दस्तु रायास्य महालक्ष्मेः उपैतु मां देवसकः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुद्धिं ददातु मे शुक्तिपासामलामज्येष्टामनाशयमाम्यहम् अभूतिमसम्मुद्धं च सर्वां निरुद्धमे गृहात् गन्धद्वारां तादृशां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तां